श्री गणेश मानस पूजा स्तोत्र वात्सल्य भाजन मगाधिप कन्यकाया मात्सर्य शून्य हृदयैर्भुवि भावनीय प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणादिनाथ आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायं योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालं रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यः तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताश्च किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमि कृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध्भजामि तु कदा कृतकृत्यभावं स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्यप्लुतामलसुवर्तिभिरेधमानं मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन्मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुदन्तान्
इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंसविकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभम् मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यः तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताश्च किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमि कृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध्भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्यप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्दे नारोग्यमद्य कलयेन च भोग्यजातं
भाग्यं न वा विषयलं पठता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवा मुनिदेर्दुदन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंसविकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभम् मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यः तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताश्च किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमि कृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्यप्लुतामलसुवर्तिभिरेधमाना मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरणद्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि
सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिप समुद्धर मां भवाब्दे नारोग्यमद्य कलये न च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिदेर्दुदन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यस् तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताश्च किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमि कृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्यप्लुतामलसुवर्तिभिरेधमानं मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मं
नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुदन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यः तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताश्च किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमि कृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध् भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्यप्लुतामलसुवर्तिभिरेधमानम् मा दर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि
आनम्रना की गणमंजुल मौलिमाला नीराज्यमान चरण द्वय विघ्न हन्तः कर्पूर दीप निवहे स्तव पाद पद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्ण पुष्पैः सन्मन्त्र पुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिप समुद्धर मां भवाब्दे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानम् वैराग्यमेव सुतरा मुपलम्भयन्मां स्वामिन् समुद्धर भवा मुनिदेर्दुदन्तान् इत्थं गणाधिपतिमानस पूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्य सौधमचिरादनुवीक्ष्यते सः वात्सल्य भाजन मगाधिप कन्यकाया मात्सर्य शून्य हृदयैर्भुवि भावनीयम् प्रत्योह जात विनिपातन लब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमे चकाभम् मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिल पुण्यसरिद्वराभ्यस् तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताश्चः किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमि कृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध्भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्यप्लुतामलसुवर्तिभिरेधमान मा दर्शयामि ननु ते तपनीयदीपं चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते
भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः कर्पूरदीप निवहे स्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिप समुद्धर मां भवाब्दे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानम् वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिदेर्दुदन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्णा मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठम् माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वम् सान्द्रीभवन्मरकतावलिमेचकाभम् मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गङ्गादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्यसमर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारणसुवारणवक्त्रतुभ्यं प्रत्याहृतैरखिलपुण्यसरिद्वराभ्यः तीर्थैर्ददाम्यमलमाचमनं च तुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताश्च किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमि कृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानम् आराध्भजामि तु कदा कृतकृत्यभावम् स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते
आज्यप्लुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायकदिव्यमन्त्रम् आमोदकं च गिरिजासुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमान चरण द्वय विघ्नहन्तः कर्पूरदीप निवहे स्तव पादपद्मं नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिपसमुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन्मां स्वामिन् समुद्धर भवाम्बुनिदेर्दुदन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः वात्सल्यभाजनमगाधिपकन्यकाया मात्सर्यशून्यहृदयैर्भुवि भावनीयम् प्रत्योहजातविनिपातनलब्धवर्ण मत्योर्जितं हृदि भजामि गणाधिनाथम् आवाहयामि गणनाथमुमामहेश सर्वस्वभूतमपनीतदुरन्तरायम् योगीन्द्रमानससरोरुहंस विकास लीलाविशेषचतुरं निगमान्तनिष्ठं माणिक्यमञ्जुलमरीचिमनोज्ञपार्श्वं सान्द्रीभवन्मरकतावलिमेचकाभं मुक्तामणिप्रकरमे दुरितान्तरालम् रत्नासनं तव हृदा परिकल्पयामि गंगादिपुण्यसरितां परिपूततीर्थैः पाद्यं तवाद्यवधिशून्य समर्पयामि अर्घ्यं ददाम्यहमनर्घगुणाभिराम प्रत्योहवारण सुवारण वक्त्रतुभ्यं प्रत्याहृतैरखिल पुण्य सरिद्वराभ्यस् तीर्थैर्ददाम्यमलमाचमनं चतुभ्यं सूक्तादिमन्त्रनिवहैरभिमन्त्रितैश्च पुण्योदकैस्तव शिरः स्नपयाम्यजस्रम् आचूडमाचरणमप्यभिषिच्य तीर्थैः आलोक्यन्नखिलमङ्गलमाननं ते आनन्दनिर्भरमनाश्चुलुकीकृताश्च किं वा भवामि सफलीकृतपुण्यजन्मा कस्तूरिका घुमघुमि कृतचन्दनानि दिव्यं दुकूलयुगलं च ददामि तुभ्यं यज्ञोपवीतमभिमन्त्रितमर्पयामि दिव्यांश्च भूषणगणान् प्रतिपादयामि जाते सुचम्पकसरोरुहकुन्दमल्ली बिल्वादिभिर्बहुविधैरितरैश्च पुष्पैः त्वामर्चयन्नमरसंहितसेव्यमानं
आराध भजामि तु कदा कृतकृत्य भावम् स्वामिन् ददाम्य गुरुगुग्गुलचन्दनानि धूपान् सुगन्धभरितान् शिवसूनवेते आज्यप्लुतामलसुवर्तिभिरेधमान मादर्शयामि ननु ते तपनीयदीपम् चोष्यैश्च भक्ष्यनिवहैश्च करम्बितं ते भोज्यं ददामि गणनायक दिव्यमन्त्रम् आमोदकं च गिरिजा सुतमोदकानां स्वामिन् परशतमपि प्रतिपादयामि आनम्रनाकि गणमञ्जुलमौलिमाला नीराज्यमानचरण द्वयविघ्नहन्तः कर्पूरदीपनिवहैस्तव पादपद्मम् नीराजयामि ननु मां परिपाहि भक्तं पुष्पाञ्जलिं प्रचुरयामि सुवर्णपुष्पैः सन्मन्त्रपुष्पमपि च प्रतिपादयामि सर्वोपचारपनिवहाश्च समर्पयामि स्वामिन् गणाधिप समुद्धर मां भवाब्धे नारोग्यमद्य कलयेन च भोग्यजातं भाग्यं न वा विषयलं पटता निदानं वैराग्यमेव सुतरामुपलम्भयन् मां स्वामिन् समुद्धर भवाम्बुनिधेर्दुदन्तान् इत्थं गणाधिपतिमानसपूजनं यः कैवल्यदं सुललितं पठतेह भक्त्या नागामि जन्म भयमस्ति तस्य पुंसः कैवल्यसौधमचिरादनुवीक्ष्यते सः।